इति श्रीनृसिंहकवचं नृसिंहकवचं वक्षे प्रग्लाधेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं नृसिंहकवचं वक्षे प्रग्लाधेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं स्वर्गमोक्षप्रधायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्घं विभूतिभिरुपासितं चतुर्भुजं कोमलाङ्घं स्वर्णकुण्डलशोभितम् और्वोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यधीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुधान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं दृजिंहो शिपा लोकरक्षात्मसंभव सर्वोपी स्तंभवास फाल मे रक्ष ध्वनि दृजिंहो मे दृशो पा सोमसूरियालोचन स्मृति मे पागरी मुनिवर्जस्तुति प्रिय नाम मे सिंहनाशस्तु मुख लक्ष्मी मुख प्रिय सर्विद्यापा नृसींहो रसना मम वक् पापइुवन सदा प्रग्लाद वह नृसींह पा मे कंठम स्को भूभरण्तृत दिव्यास्त्रशोभितजौ नृसीह पा मे भुजौ कौ मे देवरदो नृसीह पावत हृदय योगी साध्य निवासं पातु मे हरिः मद्यं पातु हिरञ्याक्षवक्षः कुक्षिविधारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोट्यकट्यां यस्यासो पातु मे कटिं गुग्ज्ञं मे पातु गुज्ञानां मन्त्राणां गुज्ञरूपधृक् ऊरुमनोभवः जानु पातु जानुनी नररूपधृत जङ्गे पातु धराबार हर्ता योऽसौ नृकेसरी सुरराज्यप्रधः पातु पादो मे ऋहरीश्वरः पुरुष पातु मे सर्वशस्तनुम् महोग्रपूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालश्चुनैरृतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंह पातु वायव्यां सोम्यां भूषणविग्रह ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयं सर्वत्र जयमाप्नोति सर्वत्र भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूतविशापहरणं परं ब्रह्मराक्षसयक्षानां दूरोत्सारणकारणं भूर्जे वा तालपात्रे वा कवचं लिखितं शुभं करमूले धृतं येन कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वम् एव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा य पटेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मनां नृ नृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वाज्यभिमन्त्र्य च पाशयेत्यो नरो मन्त्रं नृसिंहध्यानमाचरन् तस्य रोगा प्रणश्यन्ति येज स्युः कुक्षिसम्भवाः किमत्र बहुनोक्तेन भवेत् मनसा चिन्तितं यत्तु स तच्चाप्नोत्यसंशयं गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूप्यन्तं तापयन्तं दिवि भुवि तिदिजं क्षेपयन्तं क्षिपन्तं क्रन्थन्तं घोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तम् वीक्षन्तं घूर्णयन्तं करनिकरशतैः दिव्यसिंहं नमामि गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं घोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं करणिकरशतैः दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रग्लाददोक्तं श्रीनृसिंहकवचं समाप्तम्